प्रणमामि महोदयः। प्रणमामि महोदयाः। नमो नमः। सर्वेभ्यः नमः। प्रणमामि आचार्य। आचार्य जी नमो नमः। नमः। आरंभ भवेत्। आं महोदय। सर्वेभ्यः अस्मिन् 10 रूपक वर्गे नमः। अत्र उपस्थिताः ये गुरुवः ज्येष्ठाः सन्ति तेभ्यः सर्वेभ्यः अस्मिन् 10 रूपक रहस्योद्घाटन वर्गे सर्वान् प्रणमामि। अद्य अस्य प्रारम्भे मङ्गलाचरणार्थम् अहं श्रीमतः सुकण्ठयुक्तान् अभिषेक कुमार मिश्र महोदयान् सादरं प्रार्थयामि मङ्गलाचरणं कर्तुम्। एते महोदयाः सम्प्रति संस्कृतभारत्यां हजारीबागे नगरमन्त्रिणः सन्ति। पुनश्च रागस्य विषये कण्ठस्य विषये न वक्तुं पारयामि, अहं बहु सम्यक्तया गायन्ति महोदयाः। इदानीम् अहं श्रीमन्तः अभिषेक कुमार मिश्र महोदयं मङ्गलाचरणार्थं सादरं निवेदयामि महोदयः। धन्यवादः पप्पू जी। अद्य माम् अवसरं दत्तवान् भवान्। ब्रजे वसन्तं नवनीतचोरं गोपाङ्गनानां यदुकूलचोरं श्रीराधिकाया हृदयस्य चोरं चोराङ्ग्रगण्यं शरणं प्रपद्ये। कस्तूरी तिलकं ललाटपटले वक्षस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुकरे कङ्कणं सर्वाङ्गं हरिश्चन्दनं सुललितं कण्ठेश्च मुक्तावली गोपस्त्री परिवेष्टितोर्विजयते गोपालचूडामणिं सच्चिदानन्दरूपाय विष्णु विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नमः। श्रीकृष्णाय वयं नमः। सर्वेभ्यो नमो नमः। धन्यवादाः महोदयाः। इदानीं अस्य प्रारम्भे अहम् अस्य 10 रूपकस्य साहित्यशास्त्रस्य 10 रूपकस्य रहस्योद्घाटन वर्गे अहम् अद्यतन व्याख्यानस्कृते आचार्यान् महोदयान् सादरं प्रार्थयामि महोदयाः। सत्यमेव सः सुकण्ठयुक्तः अस्ति। सम्यक् रूपेण तेन स्तुतिः कृता। अस्तु, सम्प्रति 10 रूपक विषये अस्ति, परन्तु यः भारती द्विवेदी स्मारणं कृतवती आसीत् यत् कटकमेलकं प्रहसनमस्ति। मत्पार्श्वे विगते वर्षे एकः शोधप्रबन्धः भागलपुर विश्वविद्यालयतः ललित तिलका माझी भागलपुर विश्वविद्यालयतः आगतः आसीत्। मम विस्मरणे जातम् आसीत्।
अत्र यः गवेषकः अस्ति सः अस्ति आनन्दमोहन मिश्रा, निर्देशकः अस्ति मोहन मिश्रा। मोहन मिश्रा अस्ति अधुना तत्र भागलपुर विश्वविद्यालये अध्यक्ष पदे नियुक्तः अस्ति, प्रोफेसर अस्ति। यथा अत्र रांची विश्वविद्यालये मोहन गोपः अस्ति तथैव तत्र मोहन मिश्रा अस्ति। अस्तु, तर्हि तस्यैव निर्देशने इदं कार्यमस्ति। तत्र लटक मेलक विषये अनेन लिखितमेव अस्ति। पुनश्च तेन किञ्चित् अन्येषां प्रहसनानां सम्यक् रूपेण तु विवेचनं न कृतमस्ति, परन्तु किञ्चित् किञ्चित् अस्ति। अत्र तेन इदं लिखितमस्ति यत् महेंद्र विक्रम विरचित मत्त विलास प्रहसन के लगभग 500 वर्ष बाद 12वीं शताब्दी के आरंभ में कान्यकुब्ज नरेश गोविंद चंद्र के सभाकवि शंखधर व्याज ने एक प्रहसन लटक मेलकम लिखा। इस प्रहसन के शीर्षक का शब्दार्थ है धुर्तों का सम्मेलन। मॉन्टगोमरी नहीं अशुद्धि अस्ति। मॉन्टगोमरी एंड शिलर द्वौ मिलित्वा नाटकानां दत्तवन्तः सन्ति। अहं दृष्टवान् अस्मि। तर्हि अपनी बिब्लियोग्राफी ऑफ संस्कृत ड्रामा में एवं श्री मोनियर विलियम्स ने स्वकीय बृहत कोश में लटक मेलकम नामक एक अन्य प्रहसन का उल्लेख भी किया है। इसकी पुष्टि में इन विद्वानों ने साहित्य दर्पण के तृतीय परिच्छेद के एक श्लोक को भी याद किया है, किंतु सम्यक परिशीलनोपरांत यह स्पष्ट होता है कि लटक मेलक के स्थान पर ही नटक मेहलक शब्द आ गया है और यह विशुद्ध प्रमाद ही है। वस्तुत स्थिति ऐसी नहीं है, अर्थात लटक मेलक एकमेव अस्ति, द्वितीयं किमपि नास्ति। एतस्मिन् विषये अत्र विस्तरेण तेन दत्तमस्ति यत् कोऽपि लटक मेलकं प्रहसनं नास्ति, मृगः अस्ति। तद्दृष्ट्या अत्र विवेचनं कृतमस्ति। विस्तरेण अत्र अस्ति। तेन इहामृगस्य तु विवेचनमधुना अस्माभिः न कृतमस्ति, 10 रूपके अग्रे आगमिष्यति, परन्तु अत्र तेन द्वयोः मध्ये अस्य विवेचनं कृतमस्ति। एकवारं पश्यामः। प्रहसन में एक अंक होता है जो 2 दृश्यों में विभाजित हो सकता है, किंतु इहामृग में 4 अंक होते हैं। प्रहसन शुद्ध, विकृत और संकर 3 प्रकार का होता है, जबकि इहामृग के नायक उच्च कुल के नर या देवता होते हैं, अर्थात इनका एक ही प्रकार होता है। प्रहसन में साधु सन्यासी के अतिरिक्त चेट, चेटी, वेश्या, विद आदि नीच पात्रों की योजना भी हो सकती है, जबकि इहामृग में नीच पात्रों का प्रवेश नहीं के बराबर होता है। प्रहसन हास्य रस प्रधान रूपक होता है, जिसका मुख्य होता है प्रेक्षकों को ये न केन प्रकारेण हंसाना, जबकि इहामृग में युद्ध होते होते रुक जाता है। प्रेक्षकों हंसाने का यहाँ अवसर ही नहीं है। प्रहसन में प्रेमिका का प्रेम अलभ्य नहीं होता, जबकि इहामृग में नायिका का प्रेम दुर्लभ होता है। प्रहसन का विषय साधारण होता है, जबकि इहामृग व्यायोग नामक एकांक रूपक का विकसित रूप प्रतीत होता है। इत्थम अनेन प्रतिपादितमस्ति यत् लटक मेलकम इहामृगः नास्ति अपितु प्रहसनम् अस्ति। अस्तु, तर्हि अनेन प्रकारेण तेन विवेचनं कृतमस्ति। तेन लटक मेलक विषये किञ्चित् विस्तरेण दत्तमस्ति। तस्य आवश्यकता पुनः एकमस्ति हास्यार्णवः। तस्मिन् विषये सः लिखति श्री जगदीश्वर कृत हास्यार्णव अनन्य सिंधु राजा की कथा है।
जो भोग लिप्सा में लिप्त रहने के कारण राज्य कार्य को देर से नहीं संभाल सका है। अयथार्थवादी नामक नौकर को वह राज कार्य की गतिविधियों का पता लगाने के लिए भेजता है। इत्थम हास्यार्णवः अपि कोऽपि प्रहसनमस्ति। पुनः कलहाङ्कुर इति किमपि अस्ति। अनेन प्रकारेण प्रहसनानाम् उल्लेखः एषः कृतवान् अस्ति। अत एव प्रहसनानि सन्ति। लटक मेलक विषय अनेन लिखितमस्ति। प्रस्तुत प्रहसन 2 अंकों में रचित है। धूर्तों का सम्मेलन होने के कारण इसका नाम लटक मेलक रखा गया है। कवि ने दूसरे अंक में दंतुरा के विवाह का वर्णन करते हुए समाप्ति में दंतुरा परिणय का उल्लेख किया है। अतः इसे दंतुरा परिणय भी कहते हैं। लटक मेलकस्य परम नाम दंतुरा परिणयः अपि अस्ति। इसकी कहानी का गठबंधन जैन भिक्षु तथा शाक्त की प्रेम लीला के ताने बाने से जोड़ा गया है। कौल मतानुयायी सभासली कौल मतानुयायी अहम उक्तवानासम यत् पाखंडेषु कौल मतावलंबिनः ये भवन्ति अथवा हम सिद्धांतिनः ये भवन्ति तेपि पाखंडेषु परिगणिताः सन्ति। तर्हि कौल मतानुयायी सभासली अस्य नायकः अस्ति। सभासली की धर्मपत्नी का नाम कलहप्रिया है। शाक्त जी अपनी परिणीता पत्नी से उब गए थे, इसलिए मदन मंजरी के साथ अपना साठगांठ बैठाने में लगे रहते हैं। संयोगवश वहीं जटासुर नामक दिगंबर जी भी आ जाया करते हैं, किंतु उनका प्रेम दंतुरा या कुटनी अस्ति के साथ हो जाता है। वेश्या मदन मंजरी की अंगरक्षिका थी। सभासली जी स्वयं मदन नाम किंचित भिन्नम भिन्नम विचित्रम अस्ति। सभासली जी स्वयं मदन मंजरी के प्रणयी चित्त को अपनी ओर आकर्षित करने में व्यस्त दिखाई पड़ते हैं और अपने प्रयत्न से दंतुरा के साथ जटासुर दिगंबर का विवाह करा देते हैं, जिसे देखकर हंसी आती है। कवि ने प्रस्तुत वृत्त के साथ साथ मदन मंजरी के असफल प्रेमी संग्राम विसर जंतुकेतु वैद्यराज झक्की दार्शनिक भूंकट मिश्र मिथ्या शुक्ल नीरस पंडित जिसको कहा गया है और व्यसनाकार बौद्ध भिक्षु का सामंजस्य बैठाकर कहानी में एक नया रंग ला दिया है और इन कामलोलुपों को सौदा करने की रीति पर बड़ा सुंदर कटाक्ष किया है। इससे प्रहसन अत्यंत आनंदवर्धक और रुचिकर बन गया है। इस प्रकार इसकी कथा वस्तु दर्शक के मन को मुग्ध तथा अत्यंत आह्लादित करने वाली बन गई है। इत्थम लटक मेलक विषये तत्र विवेचनं कृतमस्ति। अस्तु, भारती महोदया स्मारणं कृतवती। प्रहसन विषये किञ्चित् अहम् उक्तवान्। भवतु तर्हि प्रहसन विषये जातमासीत्। किञ्चित् वक्तुम् इच्छति? धन्यवाद महोदय। नहीं, भवती धन्यवादी योग्याः अधुना स्मरणार्थं। मम स्मरणे वनासीत्। अत्रैव मत्पार्श्वे शोधप्रबन्धः आसीत्। भवतः स्मरण शक्ति तो बहु प्रशंसनीय अस्ति। स्मरण शक्ति अधुना क्षीयते। बहुवारं स्मरणे न भवति। विराज राजेन्द्र मिश्र अपि बहवः बहुनि प्रहसनानि लिखितानि। अभिराज राजेन्द्र या अहं पठितवती। तस्य अस्ति नवरस प्रहसनम् इन्द्रजालं मोदकं केन भक्षितं वाणी घटक मेलकं वधीर प्रहसनं साक्षात्कार मंडूक प्रहसनं प्रतिभा परीक्षणं प्रत्यक्ष रौरवं क्रीतानंदम स्वयंवर केतुकम शारदा अवमाननम। तर्हि एतानि नाटकानि प्रहसनानि सन्ति अभिराज राजेन्द्रमिश्रस्य।
एतानि एतानि सानि तानि सर्वाणि सर्वाणि राजेन्द्र सन्ति। मिश्रस्यैव न? आं महोदय, तस्य पुस्तकस्य एकम् अस्ति मम पार्श्वे, संस्कृत का अर्वाचीन समीक्षात्मक काव्यशास्त्र। तत्र लिखितम् अस्ति। बहूनि इत्थं मत्पार्श्वे अपि लघुप्रहसनानां बालकानां कृते प्रहसनानां किं सङ्कलनं मत्पार्श्वे अपि अस्ति। तेन लिखिता महोदय। अत्र मेरे द्वारा लिखे गए प्राय 62 एकांकियों में अधिकांश तो प्रहसन कोटि के ही हैं। 62 में से एकांकियों में से अधिकांश। तर्हि बहूनि प्रहसनानि सन्ति। नवीन प्रहसनानि सन्ति। तथैव अहं कथयामि, मत्पार्श्वे अपि एकं बालकानां कृते प्रहसनानि मत्पार्श्वे, तत्र प्रायः 10 प्रहसनानां सङ्कलनम् अस्ति। सम्भवतः संस्कृत भारती पक्षतः एव अस्ति। मत्पार्श्वे अस्ति, अत्रैव अस्ति। भारती पक्षतः अस्ति। एक बिडालं दुग्धं पीता संभवतः। तत्र बहूनि सन्ति प्रहसनानि। भवतु, तर्हि प्रहसनानां तु संख्या बृहती अस्ति। वीथि संभवतः न्यूनम् अस्ति। वीथि संभवकार। तर्हि व्यायोगस्य विवेचनं जातमासीत् किम्? मध्यम व्यायोग। मध्यम व्यायोग इत्यस्य अग्रे समोवकारः महोदय। व्यायोग इत्यस्य अर्थः अत्र दत्तः अस्ति। व्यायुज का अर्थ है अलग किया जाना। टीम में नायकों का संघात होता है, व्यायोग में वे अलग होते हैं। टीम में नायकानां संकलनं भवति, समन्वयः भवति, परन्तु व्यायोगे तेषां विलगीकरणं भवति। तर्हि मध्यम व्यायोग में भीम अपने पुत्र घटोत्कच और पत्नी हिडिंबा से अलग है, अतएव तत्र तन्नाटकं व्यायोग नाटकम् इति। अस्तु, अधुना समवकार। कार्ये समवकारे आमुखं नाटकादिवत् ख्यातं देवासुरं वस्तु निर्विमर्शास्तु संधयः। अच्छा, राजेन्द्र मिश्र महोदयस्य चर्चा जाता अस्ति। सर्वे प्रायः जानन्ति एव यत् सः महोदयः अस्मिन् वर्षे पद्मश्री सम्मानितः। विगते वर्षे अपि एकः अस्माकं मित्रेषु अस्ति, सः पद्मश्री सम्मानेन सम्मानितः। कः अस्ति? प्रोफेसर ब्रजेश कुमार शुक्ल महोदय, लखनऊ लक्ष्मणपुर विश्वविद्यालय अध्यक्ष रूपेण कार्यरतः। ब्रजेश इति नाम तस्य नास्ति, ब्रिजेश अस्ति। योगस्य संभवतः स लेखकः अस्ति किं महोदय? वाचुमार योगं सम्यक् रूपेण न स्मरामि। भवितुमर्हति। सः बहु योग्यः अस्ति, ब्रजेश कुमार शुक्ल। अधुना तु तत्र प्रायः 60 वर्षीयः अपि अधुना नास्ति, परन्तु पद्मश्री सम्मानेन सम्मानितः जातः। राजेन्द्र मिश्रः तु बहु वयस्कः अस्ति, बहु वयः तस्य अस्ति, परन्तु अधुना अभिराज राजेन्द्र मिश्रः यस्य नाट्यशास्त्र दृष्ट्या अपि एकं कार्यमस्ति। अभिराज मम निर्देशने डिलीट कार्यं कृतवती अस्ति अर्चना दुबे महोदया तस्मिन्नेव विषये। भवती कथयति यत् मम स्मरणशक्तिः अधुना अस्ति, स्मरणे नास्ति।
स्यात्। तर्हि समवकारे किं भवति? कार्ये समवकारे आमुखं नाटकादिवत् ख्यातं देवासुरं वस्तु निर्विमर्शास्तु संधयः वृत्तयो मंदकैशिक्यो नेतारो देवदानवाः द्वादशो दात्तविख्याताः फलं तेषां पृथक् पृथक् बहुवीरा रसाः सर्वे यद्वदम्भोधिमन्थने अंकैस्त्रिभिस्त्रिकपटस्त्रिशृङ्गारस्त्रिविद्रवः द्विसन्धिरङ्कः प्रथमः कार्यो द्वादश नालिकाः चतुर्दिनालिकावन्त्यौ नालिका घटिकाद्वयं वस्तु स्वभाव दैवारिक कृता स्युः कपटास्त्रयः नगरोपरोध युद्धे वाताग्न्यादिषु विद्रवा धर्मार्थ कामैः श्रृंगारो नात्र बिंदु प्रवेशकौ वीथ्यांगानि यथा लाभं कुर्यात् प्रासने यथा। समवकारस्य परिभाषा विस्तरेण दत्ता अस्ति। अस्तु, किं किम् उक्तमस्ति? कार्ये समवकारे आमुखं नाटकादिवत्। नाटकादिवत् समवकारे अपि आमुखं भवेत्। अर्थात नाटकवत् एव तत्र प्रस्तावनादिकं भवेत्। अर्थात नाटकवत् एव समवकारस्य रचना भवेदिति अनेन ज्ञायते। ख्यातं देवासुरं वस्तु निर्विमर्शास्तु संधयः। ख्यातं देवासुरं वस्तु, वस्तु ख्यातं स्यात्, प्रख्यातं स्यात्। तत्र किं भवेत्? देवासुरं, देवानाम् असुराणां वा तत्र कथा भवेत्। पुनश्च निर्विमर्शास्तु संधयः। विमर्शातिरिक्तं सर्वे संधयः तत्र भवेयुः। अर्थात केवलं विमर्श संधि अथवा अवमर्श संधि तत्र न भवेत्, अन्यथा अन्ये चत्वारः अपि संधयः भवेयुः। वृत्तयो मंदकैशिक्यो नेतारो देवदानवाः। वृत्तयः मंदकैशिक्यो, मंदकैशिकी मंद रूपेण भवेत्। अर्थात कैशिक्या तत्र उल्लेखः न स्यात्। अर्थात अन्यः तीसरा वृत्तयः भवेयुः। पुनश्च नेतारः, अत्रापि नेतारः अस्ति। अर्थात अनेके नायकाः अत्रापि भविष्यन्ति। तर्हि नेतारो देवदानवाः। देवाः अपि भवितुमर्हन्ति, दानवाः अपि तत्र नेतारः भवितुमर्हन्ति। अर्थात एकत्रैव देवाः अपि नायकाः भवेयुः, तत्रैव दानवाः अपि नायकाः भवेयुः इति। द्वादशोदात्त विख्याताः फलं तेषां पृथक् पृथक् बहुवीरा रसाः सर्वे यद्वदम्भोधिमन्थने। द्वादशोदात्त विख्याताः नेतारो देवदानवाः। तर्हि कति भवेयुः? तर्हि द्वादश। पूर्वं तत्र आसीत् यत् षोडश भवेयुः डिमे, डिमे षोडश पर्यन्तं नायकाः भवितुमर्हन्ति। अत्र द्वादश संख्या नायकानां भवितुमर्हति। तर्हि द्वादशोदात्त विख्याताः, उदात्त रूपेण विख्याताः अपि भवेयुः। अतएव समवकारस्य कथा प्रख्यात कथा भवेत्। अतएव तु ये नायकाः भविष्यन्ति ते प्रख्याताः भविष्यन्ति। अतएव द्वादशोदात्त विख्याताः फलं तेषां पृथक् पृथक्, परन्तु तेषां सर्वेषां द्वादश नायकानां फलं पृथक् पृथक् भवेत्। इत्थं न भवेत् यत् एकत्र सम्मिलिताः भूत्वैव कार्यं कुर्युः इति। बहुवीरा रसाः सर्वे यद्वदम्भोधिमन्थने।
बहुवीरा रसाः सर्वे तत्र वीर युक्ताः सर्वे नायकाः यत्वत् अम्भोधि मंथने यथा अम्भोधि मंथने समुद्र मंथने भवेत्। समुद्र मंथन विषये अहं कदापि उक्तवान् आसम् यत् थाईलैंड देशस्य राजधानी अस्ति बैंकॉक इति। तत्र बैंकॉक नगरे यत् विमानपत्तनम् अस्ति तत्र समुद्र मन्थनस्य दृश्यं दत्तमस्ति। विमानपत्तनेषु भूमेः न्यूनता भवति परन्तु तत्र प्रायः 102 मीटर लम्बायमानं तथैव उत्कृष्टं तत्र समुद्रमन्थनस्य दृश्यं चित्रितमस्ति। अत्र यदि अस्माकं देशे इत्थं भवेत् तदा जनाः कथयिष्यन्ति यत् साम्प्रदायिकाः सन्ति। तत्र अधुना मुस्लिमाः सन्ति, बौद्धाः सन्ति, तत्र समुद्रमन्थनस्य दृश्यमस्ति। अस्तु तर्हि खने यथा अनेके देवाः दानवाश्च नायकरूपेण भवन्ति तथैव समूहकारे इत्थं भवेत्। अंकैस्त्रिभिः त्रिकपटस्त्रिशृङ्गारस्त्रिविद्रवः। अत्र अंकानां योजना इत्थं भवेत् यत् तत्र त्रिभिः अंकत्रयं भवेत्। त्रिकपटं कपटस्य रूपत्रयं भवेत्। त्रिशृङ्गारः शृङ्गारस्य त्रैविध्यं भवेत्। तथैव त्रिविद्रवः विद्रवस्यापि त्रैविध्यं भवेत्। इत्थं त्रयः प्रकाराः सर्वेषां भवेयुः। तस्मिन् विषये अग्रे उक्तमेव अस्ति। पुनः अग्रे उक्तमस्ति द्विसन्धि अंकः प्रथमः कार्यो 12 नालिका। प्रथमः अंकः द्विसन्धि अर्थात प्रथमे अंके सन्धिद्वयं भवेत् अर्थात मुखं भवेत् प्रतिमुखं च भवेत्। आरम्भतः अस्ति अतएव मुखं प्रथमे अंके एव। कार्यो 12 नालिका 12 नालिकायाः कार्यं तत्र वर्णितं भवेत्। नालिका घटिका द्वयस्य एका नालिका भवति अत्रैव लिखितमस्ति। इत्थं 24 घट्यः तत्र भवेयुः। कथायां 24 घट्यः इत्यस्य तत्र कथा भवेत्। अग्रे अस्ति चतुर्द्विनालिकावन्त्यौ नालिका घटिकाद्वयम्। चतुर्द्विनालिकावन्त्यौ पुनः अंकत्रयं भविष्यति। तर्हि प्रथमे अंके 12 नालिकानां कथा भवेत् अर्थात 24 घटिकायाः कथा भवेत्। परन्तु अंकद्वयम् अधुना अवशिष्टमस्ति। तर्हि चतुर्द्विनालिकावन्त्यौ अन्त्यौ द्वौ तत्र चतुः पुनश्च द्विः नालिका। चतुर्नालिकायाः कथा द्वितीये अंके भवेत्। द्विनालिकायाः कथा
तृतीय अंक। इत्थं प्रथमे अंके द्वादश नालिकानां कथा भवेत्, द्वितीय चतस्रः नालिकानां कथा भवेत्, तृतीये अंके च द्वयोः नालिकयोः कथा भवेत्। नालिका किं कथ्यते? अत्र लिखितमस्ति नालिका घटिकाद्वयं, घटिकाद्वयम् एव एका नालिका। अस्तु, पुनः वस्तु स्वभाव दैवारिकृता स्युः कपटास्त्रयः। उपरि अस्ति कि त्रयः अंकाः भवेयुः, त्रयः कपटाः भवेयुः, त्रयः श्रृंगाराः भवेयुः, त्रयश्च विद्रवाः अपि भवेयुः। तर्हि अंकत्रयस्य विवेचनम् अभवत्। प्रथमे अंके मुखं भवेत्, प्रतिमुखं भवेत्, सन्धिद्वयस्य विवेचनम्। तत्र किं भवेत्? द्वादश नालिकायाः कथा तत्र भवेत् प्रथमे अंके। पुनश्च द्वितीये अंके चतुर्णां नालिकानां कथा भवेत्, तृतीये अंके नालिकाद्वयस्य कथा भवेत्। अत्र इत्थमपि स्पष्टं भविष्यति यत् विमर्शसन्धिः न भवेत्। मुखं प्रतिमुखं तु प्रथमे अंके अभवत्, अतएव द्वितीये अंके कर्भसन्धिः भवेत्, तृतीये अंके निर्वहन संधि भवेत्। यदि अत्र लिखितं नास्ति, परन्तु अनेन इदं स्पष्टं भवति। तर्हि अंकस्य विवेचनम्, अंकत्रयस्य विवेचनम् अत्र जातम्। अधुना त्रिकपटस्य विवेचनम्। तर्हि वस्तु स्वभाव दैवारिकृतासु कपटास्त्रयः। त्रिप्रकारकाः कपटाः स्युः। के वस्तु स्वभाव पुनश्च दैवारिकृताः। वस्तु दृष्ट्या, कथा वस्तु दृष्ट्या एव कपटस्य उल्लेखः भवेत्। कपटः छलस्य उल्लेखः भवेत्। तथैव स्वभाव दृष्ट्या, जनानां स्वभाव दृष्ट्या, देवाः दानवाः च स्युः, तेषां कपटस्य उल्लेखः स्यात्। पुनः दैवारिकृता, दैववशात् अरिकृतात्वा, शत्रुकृतात्वा कपटाः भवेयुः। देवाः दानवाः परस्परं शत्रुवत् सन्ति, अतएव तयोः मध्ये यः कपटः भविष्यति सः अरिकृतः कपटः भविष्यति, अथवा दैववशात् इदम् आगतं स्यात्। अतएव त्रयः कपटाः तत्र विवेचिताः भवेयुः। इत्थं वयं वक्तुं शक्नुमः यत् प्रथमे अंके प्रथमस्य कपटस्य, द्वितीये अंके द्वितीयस्य कपटस्य, तृतीये अंके तृतीयस्य कपटस्य विवेचनं भवेत्। पुनः नगरोपरोध युद्धे वाताग्न्यादिषु विद्रवः। अग्रे अस्ति यत् त्रिविद्रवः स्यात्, विद्रवत्रयमपि भवेत्। तर्हि किं किं भवेत्? नगरोपरोध युद्ध वाताग्न्यादिषु, नगरस्य उपरोधः, नगरस्य चतुर्भ्यः दिग्भ्यः नगरस्य उपरोधः। एकं वाक्यम् आगच्छति,
महाभाष्ये अस्ति इदं वाक्यम्। अरुणत् यवनः साकेतम्, अरुणत् यवनः साकेतम्। यवनः ये आसन ते साकेतम अर्थात अयोध्याम अरुणत् अर्थात चतुर्भ्यः दिग्भ्यः तस्य अवरोधं कृतवन्तः। तर्हि अरुणत् यवनत् साकेतम् इति वाक्यं तत्र अस्ति। तत्र इदमेव अस्ति नगरोपरोध, नगरस्य अपरोधः, पुनश्च युद्धं भवेत्, पुनश्च वाताग्न्यादिषु विद्रवः, वातेन अथवा अग्न्यादिना विद्रवः स्यात्। बहु वायुः आगच्छेत् अग्निदाहः भवेत्, इत्थं विद्रवः भवेत्। इत्थं त्रिप्रकारस्य विद्रवस्य उल्लेखः तत्र समवकारे भवेत्। पुनः श्रृंगारत्रयम्, तत्र श्रृंगारत्रयं कीदृशं? धर्मार्थ कामैः श्रृंगारो अर्थात धर्म श्रृंगारः, अर्थ श्रृंगारः, काम श्रृंगारस्य, इत्थं श्रृंगारत्रयस्य विवेचनं समवकारे भवेत्। पुनश्च नात्र बिंदु प्रवेशको, अत्र भविष्यति प्रवेशकादयः अपि न भविष्यन्ति। प्रवेशकः अर्थोपक्षेपकस्य प्रवेशकः भवति, तर्हि बिन्दो विवेचनमपि न तत्र भवेत्, पुनश्च प्रवेशकः अपि न भवेत्। अन्ते अस्ति विथ्यांगानि यथा लाभं कुर्यात् प्रहसने यथा लाभं, आवश्यकतानुसारं विथ्यांगानां विवेचनं भवेत्। त्रयोदश विथ्यांगानि सन्ति, परन्तु त्रयोदशानां विवेचनं न भवेत्, आवश्यकतानुसारं कानिचित् विथ्यांगानां विवेचनं तत्र भवेत्। और पुनः कुर्यात् प्रहसने यथा प्रहसने इत्थं क्रियते तथैव अत्रापि एतेषां विवेचनं भवेत्, एतेषां समन्वयः तत्र भवेत् इति। अनेन प्रकारेण समवकारस्य उल्लेखः कृतः अस्ति। पुनः एकवारं पश्यामः। समवकारस्य उल्लेखः अत्र अस्ति, समवकीर्यन्ते अस्मिन् अर्थः इति समवकारः। अत्र विषयाः विकीर्यन्ते, अतएव अस्य नाम समवकारः। वयं दृष्टवन्तः त्रयः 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 इत्थं कथा भिन्न भिन्न रूपेण बहु विस्तृता भवति। इत्थं समवकारे एते विषयाः भवन्ति। अस्तु, अतएव समवकारः। पुनः पश्यामः। कार्ये समवकारे आमुखं नाटकादिवत्, नाटकादिवत् समवकारे आमुखं कार्यम्। प्रस्तावना आमुखं तत्त्वविज्ञेयं नाम्ना प्रस्तावना अपि सा, अर्थात आमुखम एव प्रस्तावना। तर्हि नाटकादिवत् समवकारे आमुखं कार्ये ख्यातं देवासुरं वस्तु निर्विमर्शास्तु संधव। देवासुरयोः ख्यातं वस्तु तत्र विवेचितं स्यात्। निर्विमर्शास्तु संधयः, तत्र संधयः चत्वारः भवेयुः, यतोहि विमर्श संधि तत्र न भवेत्। पुनः वृत्तयो मंदकैशिक्यो नेतारो देवदानवा। मंदकैशिक्यो कैशिकी वृत्ति मंद भवेत्, अर्थात कैशिकी वृत्ते आवश्यकता तत्र। वस्तुतः कैशिकी वृत्ति तु श्रृंगारे भवति। अत्र श्रृंगारः तु अस्ति नहि, श्रृंगाराभासः भवितुमर्हति अत्र, परन्तु श्रृंगारः तु नास्ति, अतएव कैशिकी वृत्तिः न भवेत्। पुनश्च नेतारो देवदानवा, देवाः दानवाश्च नेतारः नायकाः भविष्यन्ति। द्वादशो दात्त विख्याताः फलं तेषां पृथक् पृथक्। पुनश्च तत्र द्वादश पर्यन्तं
नायकाः भविष्यन्ति ते सर्वे विख्याताः प्रख्याताः भविष्यन्ति। यथा फलं तेषां पृथक् तेषां फलं च पृथक् पृथक् भविष्यति। बहुवीरा रसाः सर्वे यद्वदम्भोधि मन्थने, बहवः वीरा तत्र भवेयुः, अतएव रसः तथैव भवेत्। यद्वत् अम्भोधि मन्थने, यथा समुद्र मन्थने भवति तथैव देवानां दानवानां च अत्र युद्धादिकं भवेत्। पुनः अंकैस्त्रिभिः त्रिकपटस् त्रिशृङ्गारस् त्रिविक्रमः। अस्ति भो प्राची तव सा कापि संयुक्ता अधुना भवतु। तर्हि अंकैस्त्रिभिः त्रिकपटस् त्रिशृङ्गारस् त्रिविक्रमः। अंकत्रयं भवेत् तत्र, कपटत्रयं तत्र भवेत्, शृङ्गारत्रयं तत्र भवेत्, विद्रवत्रयमपि तत्र भवेत्। तर्हि एतस्मिन् विषये अंकत्रयं कथं भवेत्? तर्हि द्विसन्धि अंकः प्रथमः, कार्यो द्वादश नालिका। द्विसन्धि अंकः, अंकः प्रथमः अंकः द्विसन्धिकः स्यात्, अर्थात सन्धिद्वयं तत्र भवेत्। सन्धिद्वयं निश्चयेन मुखं प्रति मुखम्। प्रथमाङ्कस्य कथा कीदृशी भवेत्? तत्र उक्तमस्ति यत् सा कथा 12 नालिकायाः स्यात्, अर्थात 24 घट्यः कथा तत्र वर्णिता स्यात्। पुनश्च अग्रे अंकद्वयमस्ति, तत्र वस्तु नहीं चतुर्द्विनालिकावन्त्यौ द्वितीयः अंकः चतुर्नालिकायाः कथा तत्र भवेत्। तृतीये अंके द्विनालिकायाः तत्र कथा भवेत्। अधुना तन्मया स्पष्टं करोति यत् नालिका किं भवति। तर्हि नालिका घटिकाद्वयं। पुनः अग्रे अस्ति वस्तु स्वभाव दैवादिकृतासु कपटास्त्रयः। त्रयः कपटाः तत्र भविष्यन्ति। कपटत्रयस्य विवेचनं तत्र भविष्यति। केन केन प्रकारेण? वस्तुदृष्ट्या कपटः भवेत्, स्वभावदृष्ट्या कपटः भवेत्, अथवा दैवादिकृतः कपटः। वस्तुदृष्ट्या कथा वस्तुदृष्ट्या कपटः स्यात्, स्वभावदृष्ट्या कपटः स्यात्। स्वभावः तु जनानां भवति, अतएव नायकानां स्वभावदृष्ट्या। पुनश्च दैववशात् अथवा शत्रुवशात् कपटः यः क्रियेत सः भवेत्। इत्थं त्रयः कपटाः भविष्यन्ति। पुनश्च विद्रवाः अपि त्रयः भविष्यन्ति। के? नगरोपरोध युद्धे वाताग्न्यादिषु विद्रवाः। नगरोपरोधः भवेत्, युद्धं भवेत्, अथवा वाताग्न्यादिषु विद्रवाः। वातेन अग्न्या वा विद्रवः स्यात्। तर्हि अनेन प्रकारेण विद्रवः स्यात्। पुनश्च धर्म कामयी श्रृंगारो नात्र बिंदु प्रवेशको। धर्म श्रृंगारः, अर्थ श्रृंगारः, काम श्रृंगारः वा। इत्थं त्रयः श्रृंगाराः तत्र वर्णिताः भवेयुः। पुनश्च न अत्र बिंदु प्रवेशको। तत्र बिंदु इत्यस्य न भवेत्। प्रवेशकः अपि तत्र संभवाकारे न भवेत्। पुनश्च वीथ्यांगानि यथालाभं कुर्यात् प्रहसने। यथा प्रहसने क्रियते तथैव अत्रापि वीथ्यांगानां विवेचनं कर्तुं शक्यते। अर्थात् 13 वीथ्यांगानां विवेचनम् आवश्यकं न भवति, परन्तु यदि नाटककारः इच्छति तर्हि सः इत्थं विवेचनं कुर्यात्।
अस्तु सम्प्रत्येव मम मनसि इदम् आगतं यत् अभिराज राजेन्द्र मिश्रस्य यत् नाट्यशास्त्रीयं पुस्तकम् अस्ति तदस्ति अभिराज यशो भूषण इति। नाट्यशास्त्रे यशो भूषण परंपरा एका अस्ति। एतस्मिन् विषये कोऽपि कथयिष्यति? यशो भूषण रूपेण अनेके नाट्यशास्त्रीयाः ग्रन्थाः लिखिताः सन्ति। तत्र संभवतः प्रथमः अस्ति नंजराज यशो भूषण इति। यशो भूषण परंपरायां ये नाट्यशास्त्रकारः अभवन् ते नाट्यशास्त्रस्य सिद्धान्तानां विवेचनं कृतवन्तः। पुनश्च तेषां सिद्धान्तानाम् उदाहरणं दत्तवन्तः सन्ति। कमपि आश्रयदाता रूपेण यः नृपः भवति तम् अधिकृत्य, यथा नंजराजः अत्र यस्य राज्ञः सभायां सः आसीत्, अस्य लेखकः, सः किं कृतवान्? सर्वत्र उदाहरण रूपेण स्वकीयस्य नृपस्यैव उल्लेखं कृतवान् अस्ति। इत्थं यशो भूषण परंपरा एका अस्ति। प्रायः 10 नाट्यशास्त्रीयाः ग्रन्थाः इत्थं भवन्ति ये यशो भूषण परंपरायां सन्ति। तथैव एषः अभिराज यशो भूषण इति नाम दत्त्वा, परन्तु एषः कस्यापि नृपस्य उल्लेखं न कृतवान् अस्ति। वस्तुतः सः तस्य नाम स्वयं अभिराजः अस्ति, अभिराज राजेन्द्र मिश्र। वास्तविकी स्थितिः अस्ति यत् तस्य मातुः नाम अभिराजी देवी अस्ति। अत एव सः स्वकीयं नाम स्वीकृतवान् अस्ति अभिराज राजेन्द्र मिश्र। वस्तुतः तस्य नाम तु राजेन्द्र मिश्र एव अस्ति, परन्तु सः अभिराज राजेन्द्र मिश्र इति कृतवान् अस्ति। तर्हि तत्र तेन स्वनाम्ना एव यशो भूषण परंपरा दृष्ट्या इदं नाट्यशास्त्रीयं पुस्तकं लिखितमस्ति अभिराज यशो भूषण इति। तं स्वीकृत्यैव मम निर्देशने प्रोफेसर अर्चना दुबे महोदय डीलिट इत्यस्य शोधकार्यं कृतवती अस्ति। अस्तु, केवलं समवकारः एव तु जातः, समयः तु समाप्तः एव जायते। अतः एव यदि प्रश्नाः स्युः ते आगच्छेयुः। तथापि अहं चिन्तयामि एकस्मिन् दिवसे प्रयत्नं करिष्यामि यत् तृतीयः प्रकाशः समाप्तः भवेत्। अस्तु, कोऽपि प्रश्नः? जी महोदय, नमो नमः। रामचल कथयतु। अत्र नलिका घटिका द्वयम् इति आगतं शब्दाः। तो घटिका इत्युक्ते घड़ी भवति किम्? हाँ, घड़ी हिंदी भाषायां वयं कथयामः 1 घड़ी 2 घड़ी 3 घड़ी इत्यादि रूपेण। तर्हि 24 घटिका मध्ये एकस्य दिनस्य निर्वाहः भवति इत्यहं स्मरामि। इत्थं 12 नलिका मध्ये 24 घटिका भवति इति स्वयं धनंजय एक दिनस्य गणना कर्तुं शक्नुमः वयम् अत्र आरात्रं। परन्तु
द्वितीय अंके चतुर्घटिकाया अर्थात अष्टघटिकाया कथा तत्र स्यात् पुनश्च तृतीय अंके केवलं घटिकाद्वयस्यैव कथा तत्र विवेचिता स्यात्। समीचीनं महोदय। अत्र विद्रवः इति शब्दस्य अर्थः पलायनं किम्? नहीं विद्रोह अर्थात पलायनं न किं कथ्यते त्रिविद्रवः। विद्रोह अर्थात राज्ञः प्रति यदा आक्रोशः जायते सः आक्रोशः तत्र जनाः ह्यः एव बेंगलुरु नगरे ते कृतवन्तः आसन् सः विद्रोहः भवितुमर्हति। यथा तत्र साइन बाग यथा सरकारस्य विरोधे यत् कार्यं भवति तत् कार्यं विद्रोहः। परन्तु एकस्मिन् स्थले अहं पठितं तत्र आचार्य अभिनवगुप्तपादेन तत्र डिम्ब मध्ये लिखितमस्ति डिम बिम्ब तथा विद्रवः शब्दपर्यायवाची अस्ति। डिम्ब विद्रोह शब्दपर्यायवाची है आचार्य अभिनवगुप्तपादेन इति कथितम्। भवितुमर्हति परन्तु मम ध्याने अयं विषयः न। तदा एव किञ्चित् विस्मरणं तद् भ्रमः जातः। परन्तु विद्रवः तु स एव अस्ति। आम् समीचीनं। नमो नमः महोदय, अहं मधुलिका। तीसरा श्रृंगारः तु अत्र अस्ति, कथं श्रृंगार वर्णना न अस्ति? त्रैविध्यं सत्यं। त्रैविध्यं कथं? यद्यपि रसः भवति तथा मम मनसि अपि आसीत् श्रृङ्गारः। अतः पूर्वम् अहम् उक्तवान् आसम् यत् अत्र श्रृङ्गारः न कैशिकी वृत्तिः अस्ति न भविष्यति, अतः श्रृङ्गारः न भविष्यति। समये अहम् उक्तवान् आसम् यत् श्रृङ्गाराभासः भवितुमर्हति। अत्र त्रयाणां श्रृङ्गाराणाम् उल्लेखः भवितुमर्हति, तर्हि श्रृङ्गारः अत्र न भविष्यति अपि तु श्रृङ्गाराभासः भविष्यति। सः अपि त्रिविधः। येन केन प्रकारेण धर्मश्रृङ्गारः, अर्थश्रृङ्गारः, कामश्रृङ्गारः। एतेषां विवेचनं यथा अहं स्मरामि एतेन कृतमस्ति यत् धार्मिकदृष्ट्या श्रृङ्गारभावना भवेत्, अर्थदृष्ट्या श्रृङ्गारभावना भवेत्, पुनश्च कामदृष्ट्या श्रृङ्गारभावना भवेत्। नाहं स्पष्टतया वक्तुं शक्नोमि, परन्तु यथा चिन्तयतु अर्थशृङ्गारः। वेश्यादयः ये श्रृङ्गारं कुर्वन्ति तत्र अर्थदृष्ट्यै अस्ति। धर्मदृष्टिः, अर्थदृष्टिः, कामदृष्टिश्च श्रृङ्गारः भवेत् इति वक्तुं शक्यते। तर्हि इत्थं श्रृङ्गारत्रयस्य अपि विवेचनं भवेत्। वस्तुतः अत्र अस्ति किं त्रयः भवेयुक्तं युक्ताः सन्ति, त्रिप्रकारः भवेत्, अयमपि त्रिप्रकारकः भवेत् इत्थम् अस्ति। अस्तु, नमो नमः महोदय। महोदय किञ्चित् एकं कपटत्रयं किं भविष्यति? कपटत्रयस्य तु लेखा अभवदेव। वस्तु स्वभाव अर्थात भाग्यवशात् अथवा अरिवशात् शत्रुवशात् तत्र देवदानयोः युद्धम् आसीत्। तत्र किम् आसीत्? अरिवशात्
देवा दानवैः सह दानवाः देवैः सह युद्धं यत् कृतवन्तः सन्ति तत् परिवशात् अस्ति। सीमा इच्छति स्म। नमो नमः महोदय, अहं सीमा अस्मि। समवकारे प्रवेशकः नास्ति किन्तु अन्य अर्थोपक्षेपकः अस्ति वा? संभवतः नास्ति, प्रवेशकादयः इति उक्तमस्ति। अतएव यदि प्रवेशकः नास्ति तर्हि अन्येपि अर्थोपक्षेपकाः न भविष्यन्ति। स्पष्टता नास्ति। संभवतः धनिकेन अथवा अभिनवगुप्तेन एतस्मिन् विषये विस्तरेण उक्तं स्यात्। नास्मि एतस्मिन् विषये, परन्तु अहं स्वीकरोमि यत् प्रवेशकवत् अन्ये अपि ये अर्थोपक्षेपकाः सन्ति तेषामपि प्रयोगः संभवतः समवकारे न भवेत्। यतोहि त्रयः एव तु अंकाः सन्ति। यदि अर्थोपक्षेपकः न अस्ति तर्हि सूच्यांश कथावस्तु कथं दृश्यते? तर्हि सूच्य कथावस्तुना प्रवेशः न भवेत्, परन्तु सत्यं यत् सूच्यांशानां तु आवश्यकता भवत्येव। अतएव तुलिकारूपेण सूच्यंशस्य उल्लेखः भवति। तत्र अंकावतारः अंकमुखस्य योजना तु भवितुं नार्हति, परन्तु चूलिका एतादृशी भवति यत्र सूच्यवस्तुना प्रयोगः क्रियते। यथा अहं चिन्तयामि मात्र प्रवेशकः न भवति निश्चित रूपेण। तस्य तु उल्लेखः एव अस्ति यत् प्रवेशकः न भवति। न महोदय, ऐसा धनिकः लिखति बिंदु प्रवेशको नाटकोत्तावपि न विधातव्यो। अत्र अर्थं लिखति कि बिंदु प्रवेशक के होने का विधान है, फिर भी उनकी योजना समोकार में नहीं की जानी चाहिए। अस्तु, अहं पश्चात् स्वीकृतवान् अस्मि। बिंदु प्रवेशकौ नाटकोक्तावपि न विधातव्यम्। बिंदु प्रवेशकौ नाटकोक्तौ अपि न विधातव्यौ। परन्तु अत्र तु स्पष्टतया केवलं प्रवेशकोल्लेखः। नाटके तु अस्ति एव। प्रवेशक नहीं होते। स्पष्ट रूप से नहीं कहा गया सर कि अर्थोपक्षेपक में वगैरह नहीं होंगे। ये भवितुम् अर्हन्ति केवलं प्रवेशकस्य उल्लेखः भविष्यति। यतोहि प्रवेशकेषु पात्राणि यदि भवन्ति ते तु अधम पात्राणि भवन्ति। अत्र अधम पात्राणि न सन्ति। विचारणीयः अस्ति। यतोहि प्रख्याताः सन्ति, देवाः अपि दानवाः अपि प्रख्याताः सन्ति। अतएव तेषु अधमाः न भवन्ति। अतएव प्रवेशकस्य उल्लेखः न भविष्यति, अन्येषां भवितुम् अर्हति इति। अत्र अनेन स्पष्टता तु बहु न जायते, परन्तु अभिनवगुप्तः किं कथयति एतस्मिन् द्रष्टव्यमस्ति। अस्तु, महोदय, अत्र धनिक के द्वारा जो स्पष्ट किया गया है, नाटक में यद्यपि बिंदु और प्रवेशक के होने का विधान है, फिर भी उनकी योजना समकार में नहीं की जानी चाहिए। इससे स्पष्ट होता है कि बाकी भी अर्थोक्षेपों का योजना नहीं जी, बाकी का भी नहीं होगा। इन्होंने कहा नाटक में बिंदु और प्रवेशक की योजना होने का विधान है, फिर भी उनकी योजना समवकार में नहीं की जानी चाहिए। अर्थात बाकी भी बिंदु और प्रवेशक की, अर्थात अन्येषां सर्वेषां भवितुम् अर्हति। ये नाटक के बारे में बोल रहे हैं। ये कारण नाटक में
नाटक में यद्यपि बिंदु और प्रवेशक के होने का विधान है, फिर भी उनकी योजना समूहकार में नहीं की जानी चाहिए। उपरि उक्तम अस्ति यत् समूहकारः नाटकवत् भवेत्। तर्हि नाटकवत् भवेत् तर्हि तु सर्वे भविष्यन्ति। नाटकेषु प्रवेशकः भवति, बिन्दुः अपि भवति, परन्तु समूहकारे द्वयोः प्रयोगः न भवेत्। अस्य अभिप्रायः इत्थं न प्रतीयते यत् विस्कम्भक चूलिका अंकावतार अंकास्य इत्यादयः न भवेयुः इति, अर्थात तेषां प्रयोगः भवितुम् अर्हति इति अनेन स्पष्टः भवति। अधुना स्पष्टता अस्ति। इमा महोदय यथा उक्तवती तदेव सम्यक् अस्ति। धन्यवादः। भवतु तर्हि समापयामः अद्य। आं महोदय, शान्तिमन्त्रं कृत्य निवेदयामि। श्रीमन्तः अभिषेक कुमार मिश्र महोदयाः। ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। सर्वेभ्यो नमो नमः। प्रणमामि आचार्य। नमो नमः महोदय। काहे?